ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत्पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षोडशः पाठः गतपाठः प्रवृत्तः। अस्मिन् षोडशे पाठे तत्र सर्वादौ वयं क्विप् प्रत्ययविधायकेषु सूत्रेषु णत्वसम्बद्धं विशेषं पठितवन्तः। अन्तः इति सूत्रं पदान्तस्य अनितेः णस्य णत्वं स्यात् उपसर्गस्थात् निमित्तात् परः चेत् इति अर्थः दृष्टः। हे प्राणु इति उदाहरणं साधितं। ततः मित्राणि शास्ति इति विग्रहे मित्र उपपदपूर्वकात् शासधातोः क्विपि शास इदङ्घलोः इत्यनेन इत्वे तत्र दीर्घादिकञ्च कृत्वा मित्रशीः इति रूपं साधितं। ततः आशासः क्वौ उपधायाः इत्थं वाच्यम् इति वार्तिकम् अग्रिमम् अस्माभिः पठितम्। आशीः इति उदाहरणं तत्र साधितं। पुनश्च गृ धातोः पृ धातोः क्विपि सति गीः पूः, गीः गिरौ गिरः, पूः पुरौ पुरः इत्यादीनि उदाहरणानि अपि तत्र अस्माभिः साधितानि। ततश्च इस्मन्त्रन् क्विषु च इति सूत्रं पठितम्। इसादिषु छादेः धातोः ह्रस्वः भवति ण्यन्तस्य इति सूत्रस्य अर्थः दृष्टः। तनुच्छत् इति उदाहरणं साधितम्। ततः अनुनासिकस्य कुज्झलोः इत्यादि सूत्रद्वारा मोनोधातोः इति सूत्रद्वारा च प्रतान् प्रशान् इत्यनयोः द्वयोः रूपसिद्धिः दृष्टा। अक्षद्यूः इत्यत्र अक्ष उपपदत्वात् दिवधातोः छोः षूडनुनासिके च इति सूत्रस्य प्रवृत्त्या अक्षद्यूः इत्यादीनि रूपाणि दृष्टानि। ततः ज्वरत्वर इत्यादि सूत्रेण विहितस्य ऊठः तत्र विधानस्य उदाहरणानि दृष्टानि। जूः जुरौ जुरः, जूः जूरौ जुरः, तूः श्रूः। ततः जनान् अवतीति जनौः, जनावौ जनावः, मुः मुवौ मुवः, सुमुः सुम्वौ सुम्वः। ततः मूर्च्छाधातोः राल्लोपः इति विशेषः स्मारितः। मुः मुरौ मुरः, धुर्वीत्यस्य दुहूः धुरौ धुर्वः इत्यादीनि रूपाणि तत्र दृष्टानि। ततः अग्रिमं सूत्रम् अस्माभिः पठितं गमः क्वौ इति। तत्र गम् धातोः क्वौ परतः अनुनासिकलोपः भवति इति सूत्रस्य अर्थः दृष्टः। अङ्गगत् अङ्गं गच्छति इति अङ्गगत् इति रूपं साधितम्। अत्र वार्तिकं पठितं गमादीनामिति वक्तव्यम् इति। पुरी तत् संयत् सुनत् इत्यादीनि उदाहरणानि अन्यानि अपि दृष्टानि। ततः वार्तिकान्तरं दृष्टम् ऊचगमादीनामिति वक्तव्यं लोपश्च अग्रे गूः अग्रे भ्रूः इत्यादीनि रूपाणि अत्र साधितानि। ततः स्थः कच इति सूत्रं पठितं। स्था धातोः कप्रत्ययः भवति, क्विप् च भवति इति पठितम्।
ततः शमिधातोः इति अचम्बाधितुम् इति सूत्रं भवति इति विशेषेण अस्य सूत्रस्य प्रयोजनम् अस्माभिः दृष्टम्। ततः सुपिजातौ णिनिस्ताच्छील्ये इति सूत्रम् अस्माभिः पठितुं पठ्यमानञ्च वर्तते। सूत्रस्य अर्थः आदौ दृष्टः। अजात्यर्थे सुपि धातोः णिनिः प्रत्ययः णिनिः स्यात् ताच्छील्ये द्योत्ये इति। उष्णभोजी शीतभोजी इति रूपद्वयं साधितं। दलकृत्यम् अजातौ इति कुतः उक्तं? तदर्थं ब्राह्मणानाम् आमन्त्रयिता इति उदाहरणं साधितं। ताच्छील्ये किम्? उष्णं भुङ्क्ते कदाचित् अत्र ताच्छील्यं गम्यमानं नास्ति इति कृत्वा णिनिरपि न भवति, वाक्यत्वेनैव विषयः वक्तव्यः भवति। ततः च वृत्तिकारोक्तः कश्चन मतविशेषः अत्र आरब्धः, तस्य च भाष्यविरुद्धत्वमपि प्रतिपादितं। तत्र उक्तम् इह वृत्तिकारेण उपसर्गभिन्ने एव सुपि णिनिः इति व्याख्याय उत्पत्तिभ्यामाङि सर्तेरुपसङ्ख्यानमिति पठितम्। हरदत्तमाधवादिभिश्च तदेव अनुसृतम्। एतच्च भाष्यविरोधात् उपेक्ष्यम् इति। किमर्थम् उपेक्ष्यं? तत्र भाष्यविरोधः इति कारणं तु उक्तमेव। तत्र उपसर्गे सति णिनेः अत्र प्रवृत्तेः अन्यानि अपि उदाहरणानि कविप्रयुक्तानि शिष्टप्रयुक्तानि वा अग्रे उपस्थापयिष्यति ग्रन्थकारः। तदस्माभिः पठनीयमस्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। उष्णभोजीति उष्णभोजनशील इत्यर्थः। उपसर्गभिन्न एवेति अनुपसर्ग इत्यनुवर्तते। सुब्ग्रहणं तु सत्सु दुष इति सूत्रात् उपसर्गेऽपीत्यनुवृत्तिनिवृत्तये इति भावः। उत्पत्तिभ्यामिति उत्पत्तिभ्यां परे आङि प्रयुज्यमाने सति तत्पूर्वात् सर्तेः णिनेरुपसङ्ख्यानमिति तदर्थः। उदासारिणी प्रत्यासारिणीत्युदाहरणम्। भाष्यविरोधादिति सुब्ग्रहणम् उपसर्गग्रहणानुवृत्तिनिवृत्त्यर्थम्। उपसर्गे अनुपसर्गे च सुबन्ते उपपदे धातोर्णिनिरित्येव भाष्ये उदाहृतत्वादिति भावः। तथा च उत्पत्तिभ्यामाङि सर्तेः इति वचनं नादर्तव्यम्। भाष्ये तत्पाठस्तु प्रक्षिप्त एवेति भावः। अत एव अनुगादिनः इति सूत्रप्रयोगश्च सङ्गच्छते इति ज्ञेयम् इति। एतावत् पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे तत्र पूर्वकृदन्तप्रकरणस्य 16 पाठः गतपाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे तत्र पूर्वकृदन्तप्रकरणस्यास्य 17 पाठः अग्रे आरब्धः भवति। सुप्यजातौ णिनिस्ताच्छील्ये इत्यत्रैव व्याख्याता अग्रे किं कथयन्नस्ति इति पश्यामः। कथयति उपसर्गभिन्ने एव सुपि णिनिः इति मतं, नाम काशिकाकृतः तदनुसारिणाञ्च यद्मतं शिष्टप्रयोगविरुद्धं च इत्याह। नाम इदं भाष्यविरुद्धं तु अस्ति एव, तत्तु उक्तमेव, तत्तु प्रतिपादितमेव, शिष्टप्रयोगविरुद्धमपि वर्तते इत्यत आह किमाह
प्रसिद्धश्चोपसर्गे पीणिनिरिति। मूले पङ्क्तिः अस्ति खलु, प्रसिद्धश्च उपसर्गे अपिणिनिः। एवं खलु कथयति। इत्यादौ इत्यत्र अन्वयः नाम प्रयोगाः दर्शिताः। पश्यन्तु, तत्र स बभूव उपजीविनाम् इति कस्यचित् शिष्टस्य प्रयोगः दर्शितः वर्तते काव्ये क्वचित्, केनचन शिष्टकविना व्यवहृतः प्रयोगः। अनुयायिवर्गः, अत्र अनु उपसर्ग प्राक्तनप्रयोगे उपजीविनाम् इति अस्ति, तत्र उपसर्गे सति जीवधातोः णिनिः दृश्यते। एवं खलु। अनुयायिवर्गः, अनुयायिवर्गः अत्र अनु उपसर्गपूर्वकात् या धातोः णिनिः दृश्यते। अनुयायिन् इति शब्दः अस्ति। पत्यत्यधोधामविसारी इत्यपि काव्ये बिसारी, तत्र बवयोरभेदे सति वकारस्य बकारः जायते, वि इति उपसर्गः अत्र वर्तते। एवं खलु। तर्हि अत्रापि विसारी अथवा बिसारी बवयोरभेदे स्वीकृते बिसारी इति प्रयोगः, नाम वि उपसर्गपूर्वकात् सृगतौ धातोः णिनि प्रत्ययः अस्मिन् प्रयोगे दृश्यते। भारवीप्रयोगः प्रायः एषः। अग्रे नवञ्चनीयाः प्रभवः अनुजीविभिः, प्रभवः अनुजीविभिः नवञ्चनीयाः। अत्रापि अनु उपसर्गपूर्वकात् जीवधातोः णिनि प्रत्ययः दृश्यते, अत एव अनुजीविन् इति शब्दः भवति। एवञ्च तत्र उपजीविन्, अनुयायिन्, विसारिन् अथवा बिसारिन्, अनुजीविन् इत्यादयः पर्याप्ताः प्रयोगाः तत्र दृश्यन्ते खलु। एवं किल। अतः प्रकृते तत्र काशिकाकारेण यत् प्रतिपाद्यमानं वर्तते, यत् तत्र उपसर्गे सति अयं णिनिः न भवति, नाम उपसर्गे उपपदे सति अयं णिनिः न भवति। सम्यक्। तत्तु शिष्टप्रयोगविरुद्धम् अपि वर्तते इति भावः। अग्रे व्याख्याता किं कथयति, साधुकारिणीति नाम वार्तिकम् अस्ति। तद्वार्तिकं पठामः। मूले साधुकारिण्युपसङ्ख्यानम् इत्यस्ति। तत्र साधुकारिणी इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। उपसङ्ख्यानम् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। ततः व्याख्याता कथयति, क्रियग्रहणं सर्वधातूपलक्षणम्। क्रियग्रहणं प्रकृते सर्वेषां धातूनाम् उपलक्षणभूतः भवति, सर्वान् धातून् अत्र ग्राहयति। कथयति साधुकारी नाम वार्तिकस्य अर्थं कथयति, साधुकारीत्यादिशब्दविषये तत्सिद्ध्यर्थं णिनेः उपसङ्ख्यानम् इत्यर्थः। एवं खलु। वस्तुतः अर्थविशेषः एषः। पूर्वं ताच्छील्ये सुप्यजातोर्णिनिस्ताच्छील्ये इत्युक्तं खलु। अधुना साधुकारिण्यपि अर्थे गम्यमाने तत्र धातोः णिनेः प्रत्ययः वक्तव्यः। तद् व्याख्यातरा उक्तं साधुकारी इत्यादिशब्दविषये तत्सिद्ध्यर्थं णिनेः उपसङ्ख्यानम् इत्यर्थः। एषद्भेदः अस्ति सूत्रार्थे। पश्यामः, उदाहरणे स्पष्टी भविष्यति। अग्रे कथयति, साधुशब्दे उपपदे धातोः णिनिरिति यावत्। ओहो, तथा वा। साधुशब्दः उपपदभूतः अपेक्षितः।
कथयति भाष्ये साधुकारी साधुदायीत्युदाहरणात् एवं खलु। अग्रे वार्तिकान्तरम् अपि पश्यामः, ततः परमेव उदाहरणानामपि चिन्तां कुर्मः। ब्रह्मणि वदः इत्यस्ति एवं खलु। तत्र ब्रह्मणि नाम ब्रह्मशब्दे उपपदे वदधातोः णिनेः उपसङ्ख्यानं कर्तव्यं कथयति। णिनेरुपसङ्ख्यानमिति शेषः एवं खलु। तर्हि अस्तु, साधु उपपदे सति ब्रह्मन् इति उपपदे सति धातोः णिनिः प्रत्ययः वक्तव्यः। तर्हि तदिदन्तु सुपजातोणिनिस्ताच्छील्येत्यनेनैव खलु सिद्धं भवति। साधुकार्यण्ये तत्र साधुकार्यर्थः इति नास्ति, तत् मया अन्यथा उक्तं। यतः व्याख्याता कथयन्नस्ति साधु इति उपपदे सति, साधु उपपदे धातोः णिनिः इति यावत्। ततः अपि पूर्वमुक्तवान् साधुकारी इत्यादि शब्दविषये। तर्हि साधुशब्दः एव साधुकारी शब्दभूतः भवति। अतः तत्र व्याख्याता कथयन्नस्ति अग्रे, ननु सुप्यजातोणिनिस्ताच्छील्ये इत्येव सिद्धे किमर्थम् इदं वार्तिकम् इत्यतः आहा अताच्छील्यार्थमिति एवं खलु। पूर्वं ताच्छील्यार्थे उक्तम्, अधुना अताच्छील्यार्थम् इदं वार्तिकद्वयम् उच्यमानं वर्तते इति भावः उदाह्रियते। साधुदायीति साधुतया ददाति अथवा साधु ददाति इति विग्रहे साधु उपपदे सति दा धातोः णिनि प्रत्ययः। व्याख्याता कथयति आतो युक् चुन् कृतोः इत्यनेन युगागमः भवति। साधुदायिन् इति शब्दः भवति। शौच इत्यादि विधानम् इन्नन्तानाम् अस्माभिः शब्दाधिकारप्रकरणे पठितं वर्तते, अतः तद्वयं जानीम एव। समीचीनम्। अग्रे ब्रह्मवादीति इत्यपि अस्ति खलु। तर्हि ब्रह्म वदति इति ब्रह्मवादी एवं खलु। नाम ब्रह्म विद्यापरकं कथनं वेदादिकं वदति यः सः ब्रह्मवादी। तदेव कथयति ब्रह्मवेदः इति। समीचीनम्। इति एतावान् विशेषः अनयोः वार्तिकयोः अत्र भवति। इदानीम् अग्रिमं सूत्रं पश्यामः। तत्र सुप्यजातोणिनिस्ताच्छील्ये इति सूत्रसमनन्तरमेव सूत्रम् अष्टाध्याय्याम् अव्यवहितं पठ्यते। अग्रे मूले व्याख्यायाञ्च कर्तर्युपमाने, व्याख्यायां कर्तुर्युपमाने इति जातमस्ति। तत्र उकारः मार्जनीयः, सः नास्ति। अस्तु, कर्तर्युपमाने इत्यस्ति। णिनि प्रपञ्चनमेव प्रचलति। कर्तरि इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनम्। उपमाने इति अपि सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र प्रकृतसूत्रं प्रति सुप्यजातोणिनिस्ताच्छील्येत्यतः सुपि णिनिः इत्यनयोः अनुवर्तनं भवति। धातोः प्रत्ययः परश्च एतेषाञ्च अत्र अधिकारः वर्तते। व्याख्याता कथयति चेदित्यध्याहार्यम्। कर्तरि उपमाने चेत् नाम उपमानवाचकं यत् सुबन्तं कर्तृभूतं तद् उपपदं चेत् तर्हि धातोः णिनि प्रत्ययः भवति इति भावः। व्याख्याता अग्रे कथयति मूले तु शेषपूर्णेन एव सूत्रार्थः उक्तः वर्तते, णिनिः स्यात् तावदेव। अस्तु,
अग्रे व्याख्याता कथयति ननु सुप्यजातौ इति सिद्धे किमर्थम् इदम् इत्यतः आह अताच्छील्यार्थमिति एवं खलु। परन्तु ततः पूर्वमपि किम् उक्तवान् मूले उपपदार्थः कर्ता नाम उपपदं यद्वर्तते तस्य यः अर्थः सः कर्ता स्यात्। प्रत्ययार्थस्य कर्तुः उपमानम् एवं खलु। उपपदार्थः कर्ता प्रत्ययार्थः यः कर्ता तस्य उपमानं भवति। अतः प्रत्ययः कर्तृर्थे भवति खलु। अतः उपपदार्थः प्रकृते कर्ता यः वर्तते सः प्रत्ययार्थस्य कर्तुः उपमानं भवति। तद् उदाहरणे स्फुटीभविष्यति। पश्यन्तु। आम्, इदं तु उक्तमेव अताच्छील्यार्थं जात्यर्थञ्च सूत्रम् अजातौ इत्युक्तं तत्र क्व सुप्यजातौ निस्ताच्छील्ये इत्यत्र अजातौ जात्यर्थम् अपि च अताच्छील्यार्थम् इदं सूत्रं भवति। अस्तु, उदाहरणमपि पश्यामः। उष्ट्र इव क्रोशति उष्ट्रक्रोशी। उष्ट्रः यथा क्रोशनं करोति तद्वत् उष्ट्र इव क्रोशति। तर्हि प्रकृते उपपदम् उष्ट्र इति अस्ति। इव इत्यनेन तस्य उपमानत्वं द्योत्यते। उपपदं कर्तृभूतम् एवं खलु। तच्च प्रत्ययार्थस्य कर्तुः उपमानं भवति। प्रत्ययार्थः कः कर्ता तस्य अपि उपमानं भूतम् अत्र उपपदभूतं कर्तृपदं भवति इति विशेषः अत्र अस्ति। उष्ट्रः इव क्रोशति उष्ट्रक्रोशी। तर्हि उष्ट्र उपपदे कर्तृपमानभूते उपपदे कृशधातोः णिनि प्रत्ययः लघुवद्गुणः भवति। उष्ट्रक्रोशिन् इति अत्र नान्तं पदं सिद्धं भवति। अस्य उष्ट्रक्रोशी उष्ट्रक्रोशिनौ उष्ट्रक्रोशिनः इत्यादीनि रूपाणि अत्र भवन्ति। ध्वाङ्क्षरावी इत्यस्ति। ध्वाङ्क्ष इव रौति इति विग्रहः ऋषब्दे इति भवति खलु। ध्वाङ्क्षो नाम कः इति चेत् काकः। ध्वाङ्क्ष इव रौति इति विग्रहे ध्वाङ्क्ष उपपदे रुधातोः णिनिः णित्वात् वृद्धिः भवति अचुन्यणित् इत्यनेन ध्वाङ्क्ष रौ इन् आवादेशः ध्वाङ्क्ष राव इन् ध्वाङ्क्ष राविन् इति प्रातिपदिकम् अत्र सिद्धं भवति। सम्यक्। ततः अताच्छील्यार्थं जात्यर्थं च सूत्रमिति तु उक्तमेव भवतु। एतावान् विशेषः एतावत् अत्र दृष्टः। अग्रे दलकृत्यम् अस्ति। सत्यं सत्यं। मूले पश्यन्तु। कर्तरि किम् अपूपानिव भक्षयति माषान्। अत्र तु अपूपः कर्मभूतः वर्तते, कर्तृभूतः नास्ति। उपमानत्वम् अस्ति परन्तु कर्मभूतः वर्तते, कर्तृभूतः नास्ति। अतः प्रकृते णिनिः न भवति। वाक्यत्वेन एव विषयः वक्तव्यः। अपूपान् इव भक्षयति माषान्। अग्रे उपमाने किम् उष्ट्रः क्रोशति इत्यस्ति। अत्र उपमानत्वं नास्ति। अत्र तु साक्षात् उष्ट्रः एव क्रोशनं कुर्वन्नस्ति। अतः णिनिः न भवति इति दलकृत्यद्वयेन सूत्रस्य अर्थः इतोपि स्फुटतरः ज्ञातः भवति। समीचीनं। ततः अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रे मूले व्याख्यायाञ्च सूत्रं दृश्यते व्रते इति। तत्र सूत्रे एकमेव पदं भवति। तदिदं पदं सप्तमी विभक्तेः
एकवचनान्तं भवति। सुपजातो णिनिस्थाच्छील्ये इत्यतः सुपि णिनिः अनयोः अनुवर्तनं भवति। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति णिनिः स्यादिति मूले शेषपूरणेन सूत्रार्थः उक्तः अस्ति खलु। णिनिः स्यात् स्पष्टतया सूत्रार्थं कथयति व्याख्याता। सुप्युपपदे णिनिः स्यात् व्रते गम्ये, व्रतार्थे गम्यमाने। अर्थभेदः अस्ति। समीचीनम्। स्थण्डिले शायी, क्वचिदत्र पाठभेदः अपि दृश्यते। स्थण्डिलशायी व्याख्याता कथयति तत्पुरुषे कृतिबहुलम् इत्यलुकु। तर्हि विग्रहः कथं? स्थण्डिले शेते तद्व्रतम्, एवं खलु। नाम स्थण्डिले शयनीयं मया। आयताकारः बृहदासनविशेषः अथवा स्थानविशेषः स्थण्डिलमित्युच्यते, एवं खलु। अतः स्थण्डिले एव शयनं कर्तव्यम् इति यस्य व्रतं वर्तते सः स्थण्डिलशायी। अत्र स्थण्डिल इति उपपदे शी धातोः णिनि प्रत्ययः वृद्धिः भवति। शकारोत्तरवर्तिनः ईकारस्य ऐकारः भवति वृद्धिरूपः। तस्य आयादेशः स्थण्डिलशाय इन्, स्थण्डिलशायिन् इति च तत्र सिद्ध्यति। समीचीनं। ततः अग्रिमं सूत्रं पश्यामः। इत्यलुक् इति अस्ति खलु मूले व्याख्यायां। तदनन्तरं पूर्णविरामः स्थापनीयः। मम टीकायां नास्ति, भवन्तः स्थापयेयुः। अस्तु। अस्मिन् सूत्रे एतावानेव विशेषः। अग्रिमं सूत्रम् अधुना पठामः। मूले व्याख्यायां च अग्रिमं सूत्रं दृश्यते बहुलमाभीक्ष्ण्ये इति। तत्र सूत्रे प्रथमं पदं भवति बहुलम् इति। प्रथमाविभक्तेः एकवचनान्तं भवति। आभीक्ष्ण्ये इति च सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। प्रकृते सुप्यजातो णिनिस्ताच्छील्ये इत्यस्मात् सूत्रात् सुपि णिनिः इत्यनयोः अनुवर्तनं भवति। धातोः प्रत्ययः परश्च एते च अधिकाराः सम्पद्यन्ते। तत्र आभीक्ष्ण्यविषये वयं द्वित्वप्रकरणे पठितवन्तः। पुनः पुनः भवनम् आभीक्ष्ण्यम् इति भवति। व्याख्याता कथयति जातौ अपि उपपदे प्राप्त्यर्थम् इदम्। सम्यक्। तद्ध्वनयन्नुदाहरति। अस्तु, उदाहरणं तु पश्चादस्ति। सूत्रार्थं मूले पश्यामः। पौनः पुण्ये द्योत्ये। आभीक्ष्ण्यं नाम पौनः पुण्यं। पौनः पुण्ये द्योत्ये सुप्युपपदे णिनिः। पौनः पुण्ये द्योत्ये सुबन्ते उपपदे णिनि प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भवति। उदाहरणं भवति क्षीरपायिणः उशीनराः इति। व्याख्याता कथयति क्षीरपायिण इति नाम जातौ अपि उपपदे प्राप्त्यर्थमिदं तद् ध्वनयन्नुदाहरति क्षीरपायिण इति। एवं खलु। प्रकृते णत्वं केन स्यात् तर्हि? एवं खलु। यतः णत्वं
अत्र विहितं वर्तते। प्रातिपदिकान्तनुं विभक्तिषु खलु नाम पूर्वदस्थानिमित्तात् परतः पायिन् इत्येतस्य प्रातिपदिकस्य अस्ति एषः नकारः, अतः तस्य नकारस्य णत्वं भवेत्। एवं खलु। क्षीरपायिणः उशीनराः, उशीनराः नाम उशीनरवासिनः, उशीनरदेशवासिनः क्षीरपायिणः भवन्ति इति उदाहरणमिदम् अत्र भवति। तत्र काशिकायां पश्यामश्चेत् कषायपायिणो गन्धाराः, क्षीरपायिणः उशीनराः, सौवीरपायिणो बाह्वीकाः इति इमानि उदाहरणानि दृश्यन्ते। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं भवति मूले व्याख्यायाञ्च मनः इति। तत्र मनः इति सूत्रे एकम् एव पदं भवति। मन् इत्येतस्य पञ्चमी विभक्तेः एकवचनम् इदं भवति। तत्र प्रकृतसूत्रं प्रति सुप्यजातो णिनिस्ताच्छिल्येत्यतः सुपि णिनिः इति च अनुवर्तते। धातोः प्रत्ययः परश्च एते च अनुवर्तन्ते। व्याख्याता कथयति दैवादिकस्य एव मनेः ग्रहणं न तु तानादिकस्य, दिवादिगणस्य गणस्थस्य एव मनधातोः ग्रहणं न तु तनादिगणे विद्यमानस्य इति भावः। कुतः नैव अग्रे वदति बहुलग्रहणानुवृत्ते। ओहो हा हा, दैवादिकस्य एव भवति इति बहुलग्रहणानुवृत्तिद्वारा इदमत्र निश्चीयते। कुतः बहुलमाभीक्ष्णे इत्यतः बहुलमित्यस्य अनुवर्तनं भवति। तदाह सुपि मन्यतेरिति सूत्रार्थः सुपि मन्यते णिनिः स्यात्। अतः बहुलग्रहणस्य गतसूत्रे यदि साक्षात् प्रयोजनं सद्यः न दृश्यमानम् अस्ति तर्हि प्रकृतसूत्रे तु तस्य प्रयोजनम् अवगन्तव्यमेव। समीचीनं। किं कथयति सुपि मन्यतेः सूत्रार्थः उक्तः खलु। सुपि नाम सुबन्ते उपपदे मन् धातोः णिनिः स्यात्। मनुतेर्ग्रहणे तु बाधकम् उत्तरसूत्रे वक्ष्यते। नाम अत्र तानादिकः धातुः नास्ति, तस्य ग्रहणे तु बाधकम् अग्रिमं सूत्रं नाम उत्तरसूत्रे अग्रे वक्ष्यते किञ्चन बाधकं, सः बाधकविचारः अग्रे आगमिष्यति। तर्हि किमुदाह्रियते? दर्शनीयमानी। कथं विग्रहः? दर्शनीयं मन्यते इति विग्रहः। दर्शनीयं मन्यते इति विग्रहे दर्शनीय इति उपपदे मनधातोः णिनि प्रत्ययः अत उपधायाः इत्यनेन उपधा वृद्धिः भवति। दर्शनीयमानिन् ततः विभक्तिकार्ये कृते दर्शनीयमानी, दर्शनीयमानी, दर्शनीयमानिनौ, दर्शनीयमानिनः इत्यादयः प्रयोगाः अत्र सिद्ध्यन्ति। समीचीनं। वस्तुतः इदमपि सूत्रम् अताच्छील्यार्थकं स्यात् इति भाति। विशेषः कश्चन स्यात् यदि अग्रे पश्यामः। अस्तु, इदानीम् अग्रिमं सूत्रं वयं पश्यामः। अग्रे सूत्रं दृश्यते मूले व्याख्यायाञ्च। तत्र आत्ममानेखश्च इत्यस्ति। साक्षात् मनः इति सूत्रसमनन्तरमेव इदं सूत्रं भवति। तत्र आत्ममाने
इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। खः इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं। च इति च अव्ययपदं भवति। समीचीनम्। तत्र मननं मानः भवति। तद् व्याख्याता अग्रे कथयन्नस्ति आत्मनः स्वस्य मानः अर्थात् मननम् आत्ममानः। आत्मनः मानः आत्ममानः, मानः नाम मननम्, एवं खलु। षष्ठी तत्पुरुषसमासः अत्र द्रष्टव्यः। सुप्यजातौ णिनिस्ताच्छील्यत्यतः सुपि णिनिः अनयोः अनुवर्तनं भवति। मनः इति च सूत्रमत्र अनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्बध्यन्ते। समीचीनम्। व्याख्याता कथयति स्वकर्मके मनने इति। मूले पश्यन्तु। स्वकर्मके मनने वर्तमानात् मन्यते नाम स्वकर्मके मनने अर्थे गम्यमाने अथवा स्वकर्मके मनने वर्तमानः यः धातुः मन् इति तस्मात् मन्यतेः तस्मात् सुपि नाम सुबन्ते उपपदे सति खश् स्यात्। खश् इति प्रत्ययः भवति। चाण्णिनिः नाम आत्ममाने खश्च च इति अपि पठितः अस्ति खलु। अतः च ग्रहणसामर्थ्यात् णिनेः अपि अत्र ग्रहणं भवति इति भावः। समीचीनम्। ततः अग्रे कथयति पण्डितं मन्य इति। उदाह्रियते। पण्डितम् आत्मानं मन्यते पण्डितं मन्यः पण्डितमानी इति उदाहरणद्वयं भवति। सम्यक्। तर्हि पण्डितम् आत्मानं मन्यते इति विग्रहे सति पण्डित इति उपपदे मनधातोः खश् तस्य अ अवशिष्यते। खकारस्य इतसंज्ञा शकारस्यापि इतसंज्ञा भवति। खशः शित्करणात् प्रकृते विकरणप्रत्ययः श्यन्नागच्छति। तद्व्याख्याता कथयन्नस्ति खशः शित्वेन सार्वधातुकत्वात् श्यन् प्रत्ययः भवति इति भावः। अतः पण्डित मन्या आ अर्थात् खशः आ पररूपं भवति। पण्डित मन्य खित्वात् खिदन्तत्वं वर्तते। कथयति व्याख्याता अरुर्दुषत् इति मुम् अरुर्दुषदजन्तस्य मुम् इत्यनेन सूत्रेण मुमागमः भवति इति भावः। सम्यक्। अग्रे कथयति मूले द्रष्टव्यं पण्डितमानी पण्डितमात्मानं मन्यते इत्येतस्मिन् अर्थे णिनि प्रत्ययः अपि भवति। मुमे अवसरः नास्ति अतः खित्परकत्वं नास्ति। णिनिः खिन्नास्ति णिनिः खिन्नास्ति इति कृत्वा प्रकृते णिनेः पक्षे मुमागमोऽपि न भवति। अतः पण्डितमानी इत्येव भवति। पण्डितं मन्यः पण्डितमानी इति एव भवति इति भावः। एवं खलु। अग्रे कथयति खित्वात् अस्तु तानादिकस्य मनेर्ग्रहणे तु उविकरणः स्यात्। नाम तस्य यदि ग्रहणम् अत्र क्रियेत तर्हि तु तत्र उविकरणप्रत्ययः स्यात्। तेन किं मनु पण्डितमनु खश् खश अवशिष्यते पण्डितमन्व मुमागमे सति पण्डितं मन्वः इति अनिष्टं रूपं स्यात्। अतः बहुलग्रहणात् प्रकृते मनः इत्यत्र दैवादिक एव गृह्यते। समीचीनम्।
अनिष्टं रूपमत्र स्यात् पण्डितमन्वः इति एतदर्थं बहुलग्रहणसामर्थ्यात् पण्डितमन्यः इत्येव प्रयोगः सिद्ध्येत् तदर्थं दैवादिक एव धातुः अत्र गृह्यते इति भावः। समीचीनम्। ततः अग्रे व्याख्याता कथयति कालीम् आत्मानं मन्यते इत्यर्थे खशिष्यनि कृते आह। एवं खलु। तत्र काली उपपदे मन्धातोः खश्यन् काली मन्य इति जातं। किमाह खित्यनव्ययस्य सूत्रं पूर्वं पठितम्। एवं खलु। एतेन ह्रस्वः भवति। कथयति स्त्रियाः पुंवदिति पुंवत्वं बाधित्वा परत्वात् ह्रस्वित्यर्थः। स्त्रियाः पुंवदभाजपुंसकातनुसमानाधिकरणे स्त्रियामपूर्णी क्रियादिषु इति सूत्रं पूर्वं पठितं खलु। तेन पुंवदभावः प्राप्तः, परन्तु एतेन परत्वात् ह्रस्वः भवति। अतः कालिं मन्या इति भवति। णिनेः पक्षे अत्रापि कालीमानिनि तत्र तु ह्रस्वः न स्यात्। तत्र कालीमानिनि इत्येव स्यात् इति, यतः निमित्तं परतः नास्ति खलु। अतः समीचीनम्। ततः अग्रे दलकृत्यं प्रस्तूयते। अनव्ययस्य किं दिवा मन्या इत्यस्ति। तत्र व्याख्याता कथयति अधिकरणशक्तिप्रधानस्यापि दिवाशब्दस्य वृत्तिविषये कर्मत्वं बोध्यम्। अधिकरणशक्तिप्रधानः दिवा इति, परन्तु कर्मत्वम् अस्य बोध्यं भवतु। तेन किम् अनव्ययस्य किं नाम खित्यनव्ययस्य इत्यत्र दिवा इति अव्ययम् अस्ति, अतः तेन अत्र ह्रस्वः न भवति। खित्यनव्ययस्य इत्यत्र खिति इत्येव उच्येत, अनव्ययस्य इति नोच्येत यदि, तर्हि अव्ययभूतस्य दिवा इत्येतस्यापि ह्रस्वे सति दिवमन्यः इति दिवमन्या इति अनिष्टं रूपं भवति स्म। एवं खलु। व्याख्यातुः पङ्क्तेः तु बोधः नाम विग्रहः कथं वक्तव्यः। आत्मानं दिवा मन्यते इति दिवा मन्या। तर्हि आत्मानं दिवा मन्यते इत्यत्र दिवा इत्येतस्य कर्मत्वं खलु वक्तव्यं। मनधातुः सकर्मकः खलु। अतः एवं वृत्तिविषये अस्य कर्मत्वं भवति। यद्यपि अधिकरणशक्तिप्रधानमिदमव्ययं, तथापि वृत्तिः च प्रकृते कृद्वृत्तिः वर्तते एव। एवं खलु इति कश्चन विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रे पुनः षष्ठाध्याये प्रविष्टः अस्ति ग्रन्थकारः। व्याख्याता सूत्रं प्रति इङ्गितं करोति। इच एकाचः मूले पश्यामश्चेत् इच एकाचों प्रत्ययवच्च इति भवति सूत्रं। तत्र इचः इच् इति शब्दस्य षष्ठीविभक्तेः एकवचनम् इदं भवति। इचः एकाचः। एकाचः इति अपि षष्ठीविभक्तेः एकवचनान्तमेव भवति। अं प्रत्ययवत्। अं चासौ प्रत्ययश्च अं प्रत्ययः। अं प्रत्ययेन तुल्यम् अं प्रत्ययवत्। एवं खलु। वत् इति अस्ति चेत् अतिदेशप्रसङ्गः एषः इति अवगन्तव्यं। च इति अव्ययपदं भवति। व्याख्याता कथयति एकाचः अम् इति छेदः अस्तु, तत्तु दृष्टमेव। अं प्रत्ययवत् इति अव्ययं भवति, च इत्यपि अव्ययं भवति। एकाचः इति षष्ठ्यन्तमुक्तम्, इचः इत्यपि षष्ठ्यन्तमेव उक्तम्।
अं च इति एकशेषः ओहो तथा अं प्रत्ययवत् इत्यत्र यः अं वर्तते तत्र एकशेषः वर्तते अं च इति एकं विधेयसमर्पकं नाम अं विधानं भवति इच एकाचः अमिति प्रथमं वाक्यम् इचः एकाचः अं भवति इति प्रथमं वाक्यम् इचः इति एकाचः इति च पञ्चमी एवं खलु पूर्वमया षष्ठी उक्ता खलु अस्तु पञ्चमी अस्ति सद्यः पश्यामः कथयति अलूत्तरपदे इति उत्तरपदाधिकारात् आक्षिप्तं पूर्वपदम् इचा विशेष्यते तदन्तविधिः तदाह इजन्तात् एकाचोऽं स्यात् मूले उक्तं खलु इजन्तात् एकाचः इजन्तः यः वर्तते धातुः एकाच च यः वर्तते तस्मात् अं भवति एवं खलु कथयति मुमोपवादः मुमः अपवादः अयं वर्तते द्वितीयम् अं पदम् अमः एकशेषः अस्ति इत्युक्तं खलु कथयति द्वितीयम् अं पदं प्रत्ययवत् इति एकदेशेन प्रत्ययेन समानाधिकरणं सम्बध्यते असामर्थ्ये वति प्रत्यय आर्षः असामर्थ्ये सति वति प्रत्ययः न स्यात् समर्थानां प्रथमाद्वा इति उच्यते खलु तथापि आर्षत्वेन तत्र वति प्रत्ययः ज्ञेयः अं प्रत्ययवदिति इति द्वितीयं वाक्यं सम्पद्यते स्वादिप्रत्ययेषु यत् द्वितीया एकवचनं तदेव अत्र अम् इति विवक्ष्यते व्याख्यानात् तदाह स च स्वाद्यं वदिति एतत् सर्वं भाष्ये स्पष्टं नाम एवं रीत्या सूत्रार्थः अत्र लब्धव्यः इति भाष्ये उक्तं वर्तते अस्तु सूत्रार्थं पश्यामः इजन्तात् नाम समग्रं वाक्यद्वयापन्नमपि सूत्रार्थं पश्यामः किं कथयति इजन्तात् एकाचः अं स्यात् सः च स्वाद्यंवत् खिदन्ते परे नाम इजन्तः एकाच् यत् पूर्वपदं वर्तते धातुः नास्ति अत्र पूर्वपदं ग्राह्यं यतः उत्तरपदे इति अधिकारे वर्तते खलु नाम इजन्तम् एकाच् च यत् पूर्वपदं वर्तते तस्य अमागमः अम् इति आगमः वर्तते मित् अस्ति एषः तस्य अमागमः भवति अपि च अयम् अम् स्वादिषु यः पठ्यते अं स्वौजस अमौढ्यस तद्वत् भवति खिदन्ते परे आम् तथा चेत् अयं मित् नास्ति इति अपि अवगन्तव्यम् यतः स्वादिषु विद्यमानः अं यः अस्ति सः तु मित् नास्ति खलु एवं खलु न विभक्तौ तु स्माः इति खलु उच्यते अस्तु पश्यामः लक्ष्ये इतोपि स्पष्टीकरणं भविष्यति लक्ष्ये नाम उदाहरणे व्याख्याता कथयति खिदन्ते परे इति खिदन्ते उत्तरपदे परत इत्यर्थः खित्यनव्ययस्य इत्यतः खिदित्यनुवर्तते भावः एवं सन्ति खलु तत्र सूत्राणि कथं खित्यनव्ययस्य अरुर्दिषदजन्तस्य मुं तदनन्तरम् इदमस्ति इच एकाचों प्रत्ययवच्च इति सम्यक् इति सूत्रार्थः व्याख्याता कथयति अं प्रत्ययवदि इति अतिदेशस्य प्रयोजनमाह औतोंशसोः मूले पश्यन्तु औतोंशसोः इति अस्ति खलु तत्र शब्दाधिकारे इदं सूत्रं पठितं भवन्तः स्मरेयुः आ ओत इति छेदः इति तत्र उच्यते खलु ओकारात् अंशसोः परे आकारः आदेशः स्यात् एवं खलु तर्हि अस्तु औतंशसो इति सूत्रमपि स्मृतम् उदाहरणं पश्यामः गामन्यः एवं खलु कथं विग्रहः आत्मानं गां मन्यते खलु
आत्माने खश्चा इत्यनेन खश् प्रत्ययः तस्य ख अ अवशिष्यते। गो उपपदे मन्धातोः ख विकरणप्रत्ययः श्यन् पररूपं गो मन्या इति जायते। इच् एकाचों प्रत्ययवच्चा गो इजन्तः अस्ति, एकाच च अस्ति, अतः अस्य अमागमः। एवं खलु। अयञ्च स्वादिषु पठितः यः अम् तद्वत् अयम् आगमः भवति। अतः औतोंशसोः इत्यनेन गो इत्यत्र विद्यमानः यः ओकारः तस्य आत्वं भवति। अतः गां मन्यः मेलनेन गां मन्य। ततः विभक्तिकार्ये कृते सति गां मन्यः इति उदाहरणं सिद्धं भवति। तत्सर्वं व्याख्याता अपि कथयन् अस्ति। पश्यन्तु, गामात्मानं मन्यते इत्यर्थे मनेः खशिष्यन् सुपो लुक् गोशब्दात् अं प्रत्यय वदिति अतिदेशात् मकारस्य न विभक्तौ तु स्मादि नेत्वं। सम्यक्। औतोंशसोः इति ओकारस्य आकार इति भावः। गां मन्यः। सम्यक्। इदानीं अग्रे कथयति। अं प्रत्ययवदित्यस्य प्रयोजनान्तरमाह वांशसोः इति। तत्र शब्दाधिकारे एव स्त्रीप्रत्ययनिरूपणसमये वांशसोः इति सूत्रम् अस्माभिः पठितम्। एवं खलु। अमिषसि च स्त्रियाः इयं वा स्यात्। स्त्रियं स्त्रीम् इति उदाहरणं तत्र पठितं खलु। यदि अत्र च अं प्रत्ययवत् इति अतिदेशः यः कृतः तस्य प्रयोजनान्तरं वांशसोः इति भवति इति भावः। कयोः उदाहरणयोः अथवा कस्मिन् उदाहरणे तत् कथयति। स्त्रियं मन्यः स्त्रीं मन्यः। व्याख्याता कथयति स्त्रियम् आत्मानं मन्यते इत्यर्थे मने खशि श्यन् मनेः खशि इति तत्र विसर्गः वक्तव्यः इति भाति। मनेः खशि श्यन् सुपोलुक् स्त्रीशब्दात् वांशसोः इति इयं विकल्पः। सम्यक्। अतः इयङः पक्षे स्त्रियं मन्यः इति भविष्यति। इयङभावपक्षे स्त्रीं मन्यः इति भविष्यति। व्याख्याता कथयति अत्र यकारात् अकारश्रवणार्थम् अं विधिः मुमि तु अकारो न श्रूयेत इति। अतः अं विधेः इदं प्रयोजनम् अस्ति। स्त्रीं मन्यते कथयति इयङभावपक्षे अमिरूपम् अं प्रत्ययवदित्यस्य प्रयोजनान्तरमाह। इतोपि प्रयोजनम् अस्ति अं प्रत्ययवदिति अतिदेशस्य। किं प्रयोजनमस्ति उच्यते। नरं मन्ये इति। एवं खलु। कथयति व्याख्याता नृ इति अविभक्तिकम् उदाहरणे नृशब्दस्य समावेशसूचनार्थं नरमात्मानं मन्यते इत्यर्थे मनेः खशः श्यन् सुपो लुक् नृशब्दात् अं प्रत्ययवदिति अतिदेशात् ऋतोङि सर्वनामस्थानयोः इति गुणः। एवं खलु। अत्रापि रेफात् अकारश्रवणार्थः अं विधिः। उदाहरणं किं नरं मन्यः गुणः भवति अमि परतः। यथा नृशब्दस्य द्वितीयाविभक्तेः एकवचने नरम् इति तद्वत् प्रकृतेपि सत्कार्यं भवत्येव। अतः नरं मन्यः इति सिद्ध्यति उदाहरणम्। कथयति मुमि तु अकारो न श्रूयेत अं प्रत्ययवदित्यस्य प्रयोजनान्तरमाह। इतोपि अस्ति प्रयोजनं भोः किं भुवं मन्यः। कथयति व्याख्याता सिद्धिं रूपसिद्धिं दर्शयति। भुवमात्मानं मन्यते इति मनेः खश् श्यन् सुपो लुक् भूशब्दात् किं जातं भू अं मन्य
कथयति अं प्रत्ययवदिति अतिदेशात् अचिष्णुधातुर्वाङ्योर्यम् इति उवङ् भुवं मन्य कथयति अतिदेशाभावे तु उवङ् न स्यात् तस्य अजादिप्रत्यये विधानात् एवं खलु। अतः अतिदेशस्य इदमपि प्रयोजनं भवति। अग्रे कथयति श्रियमात्मानं मन्यते श्रियं मन्यं कुलम् इत्यपि प्रयोजनान्तरमस्ति इति भावः एवं खलु। कथयति श्रियमन्यं कथयति श्रियमन्यमिति मनेः खश् श्यन् तत्र कस्मिन् उपपदे सति श्री इति उपपदे सति श्री मन्य श्री अं मन्य श्रीमन्यम् इति उच्यमानमस्ति खलु। पश्यामः कः विशेषः इति। मनेः खश् श्यन् अत्र मननक्रियां प्रति कुलत्वेन रूपेण कुलं कर्तृ तस्यैव कुलस्य अध्यारोपितश्रीत्वेन रूपेण कर्मत्वं चेति स्थितिः। एवञ्च श्रीशब्दस्य नित्यस्त्रीलिङ्गस्यापि कुले लक्षणया वृत्तेर्नपुंसकत्वं यत्र हि प्रातिपदिकस्यैव लक्षणा प्रसिद्धा तत्र पूर्वलिङ्गत्यागः नाम श्री इति शब्दः नपुंसकलिङ्गे गृह्यते इति भावः। यथा प्रकृते श्रीशब्दः यत्र तु पदस्य लक्षणा न तु तत्र पूर्वलिङ्गत्यागः यथा गङ्गायां घोष इत्यादौ पुंयोगादाख्यायाम् इति सूत्रे प्रकृतसूत्रे च भाष्यकैयटयोः मर्यादा स्थिता। एवञ्च कालिं मन्यं कुलम् इत्यत्र कालिशब्दस्य न स्त्रीलिङ्गपरित्यागः प्रयोगानुसारेण तत्र पदलक्षणायाः एव अभ्युपगमात् श्रियमन्यं कुलम् इत्यत्र तु प्रयोगानुसारात् श्रीशब्दस्य प्रातिपदिकस्य एव लक्षणेति पूर्वलिङ्गपरित्यागात् नपुंसकलिङ्गत्वम् एव आश्रीयते। ततश्च श्रीशब्दस्यात्र नपुंसकत्वात् खित्यनव्ययस्य इति बहिरङ्गं बाधित्वा ह्रस्वनपुंसके प्रातिपदिकस्य इति ह्रस्वः एव न्याय्यः खलु। मुमपवादे इच एकाचः इति अमीकृते तस्य स्मोर्नपुंसकात् इति लुक् नपुंसकत्वम् अतएव सः संशयः जातः खलु श्रियं मन्यः इति कुतः नाम तत्र अमहमकारः कुतः न श्रूयते इति चेत् स्मोर्नपुंसकात् इत्यनेन लुक् तस्य भवति। तथा च श्रीमन्यं कुलमिति सिद्धम् एवं खलु। ह्रस्वनपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः भवति अपि च तत्र स्मोर्नपुंसकादित्यनेन लुक् भवति। कथयति न च गां मन्यः इत्यादावपि सुपोधातुप्रातिपदिकयोः इति लुक् स्यात् इति वाच्यम् इच एकाचः इति अमः सुपोधातु इति लुगपवादत्वादिति भावः। परन्तु श्रियं मन्यं कुलम् इत्यत्र तु भवत्येव। कथयति सोमोर्नपुंसकात् इति लुकस्तु नायं विधिः निर्बाधकः मध्ये अपवादन्यायात् इति प्रकृतसूत्रभाष्यकैयटयोः स्पष्टं तदाह मध्ये अपवादन्यायः नाम मध्ये अपवादः पूर्वान् विधीन् बाधन्ते न तु उत्तरान्। तदाह किमाह भाष्यकारवचनात् श्रीशब्दस्य ह्रस्व इति मूले अस्ति खलु। भाष्यकारवचनात् श्रीशब्दस्य ह्रस्वः मुम् अमोः अभावश्च कथयति ह्रस्वोनपुंसके इति शेषः मुमोरभावश्चेति मुमपवादस्य अमः स्वमोर्नपुंसकादिति लुकि सति तयोः प्रयोगाभावः भवतीत्यर्थः इति भाष्यमपि अत्र प्रामाण्यं भवति भोः इति अत्र विशेषः कश्चन शास्त्रार्थः उक्तः वर्तते। समीचीनम्। अतः आत्मानं श्रियमात्मानं मन्यते कुलम् इति चेत् श्रियं मन्यम् इति न कदापि वक्तव्यं श्रिमन्यम् इत्येव वक्तव्यम्। श्रियं मन्यम् इति न श्रिमन्यम् इत्येव वक्तव्यं। समीचीनम् इति अयं कश्चन विशेषः प्रकृते भवति। एतावान् विशेषः इच एकाचों प्रत्यपच्यति सूत्रगतः अस्माभिः दृष्टः। इतः अग्रिमं सूत्रमादाय अग्रिमे पाठे वयम् उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एष 17 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।